अंगित्वानुपपत्तेश्च एतावत्पर्यन्तं किमुक्तम् अचेतनप्रधानस्य प्रवर्तकं किमपि नास्ति। नित्यसंयोगाभ्युपगमे नित्यसृष्टिः स्यात्। कादाचित्कसृष्ट्युपपादनाय प्रवर्तकस्य अन्यस्य अपेक्षा वर्तते। तच्च नास्ति। जीवस्तु स्वभावतः असङ्गः, तस्मात् तस्य प्रवर्तकत्वं न वक्तुं शक्यते इत्युक्तम्। इत्युक्ते अचेतनप्रधानसम्बन्धकृतमेव जीवस्यापि प्रवर्तकत्वं वक्तव्यम्। एवञ्च अन्योन्याश्रयोऽपि भवति। सम्बन्धस्तु कादाचित् कः उपपादनीयश्चेत् अन्यापेक्षा कृतः वक्तव्यः। अन्यश्च अपेक्षकः कथम् अपेक्षको जातः, तस्य असङ्गत्वव्याकोपः वक्तव्यः इत्यादि क्लेशाः उक्ताः। अनन्तरम् अङ्गित्वानुपपत्तेश्च इतश्च न प्रधानस्य प्रवृत्तिरु अवकल्पते यद्धि सत्वरजस्तमसाम् अन्योन्यगुणप्रधानभावम् उत्सृज्य साम्येन स्वरूपमात्रेण अवस्थानं सा प्रधानावस्था। तस्याम् अवस्थायाम् अनपेक्षस्वरूपाणां स्वरूपप्रणाशभयात् परस्परं प्रत्यङ्गाङ्गिभावानुपपत्तेः इति। परस्परं प्रति गुणानां परस्परं प्रति अङ्गाङ्गिभावो न घटते। अङ्गित्वानुपपत्तेश्च एकः अङ्गी इतरौ द्वौ गुणौ अङ्गौ अङ्गे इति वक्तव्यं। किमर्थम् अङ्गे इत्युक्ते अस्य उपकारकत्वात्। एकस्य कार्यकारित्वे अन्ययोः तत्र अभिभूतत्वं वक्तव्यं। तत् इदमेव वैषम्यं नाम। एतत्तु स्वतो न भवति, पूर्वोक्तयुक्तेरेव किञ्चित् अनुकर्षणम् इदं। पश्यन्तु, प्रधानस्य प्रवृत्तिः न अवकल्पते। किं नाम प्रधानं? सत्वरजस्तमसां साम्यावस्था प्रधानम् इति सूत्रमेव अस्ति। तदनुसारेण लिख्यते यद्धि सत्वरजस्तमसाम् अन्योन्यगुणप्रधानभावम् उत्सृज्य, अन्योन्यगुणप्रधानभावं विना साम्येन स्वरूपेण अवस्थानं सा प्रधानावस्था इति उच्यते। तस्याम् अवस्थायाम् अनपेक्षस्वरूपाणां स्वरूपप्रणाशभयात् परस्परं प्रति अङ्गाङ्गिभावानुपपत्तेः इत्युक्ते अनपेक्षस्वरूपाणां नाम अनपेक्षस्वभावानाम् इत्यर्थः। कोऽपि गुणः अन्यं गुणं नापेक्षते। किमर्थम् अन्यस्य अधीने तिष्ठति अन्यः गुणः? अन्यम् अपेक्ष्य खलु वक्तव्यं। कश्चित् अन्यस्य अधीने तिष्ठति इत्युक्ते तस्य अपेक्षा वर्तते इति कृत्वैव। इदानीं साम्यावस्थायां कस्यापि गुणस्य अन्यापेक्षा नास्ति इति स्थिते तस्याम् अवस्थायां साम्यावस्थायाम् इत्युक्ते प्रलयावस्थायाम् अनपेक्षस्वरूपाणां येषां ते अनपेक्षस्वरूपाः सत्वरजस्तमो गुणाः तेषां स्वरूपप्रणाशभयात् यदि अन्यस्य गुणभावं भजेत तर्हि परिणामः अन्यरूपेण परिणामो भविष्यति। स्वरूपपरिणामस्तु सर्वदा अस्ति, परन्तु अन्यरूपेण परिणामो भविष्यति इति कृत्वा स्वरूपप्रणाशभयात् नाम परस्परसाङ्कर्येण परिणामाः अचेतनप्रधानस्य जायन्ते इत्येव। प्रलयावस्थायामपि परिणामो वर्तते सत्वरजस्तमो गुणानां स्वरूपपरिणामः इति वर्तते। प्रसवधर्मी इत्युक्तं कारिकायां सर्वदा परिणामशीलं। तदेव विवक्षितं। मिश्रितपरिणामाः भवन्ति, सा एव सृष्टिः इति उच्यते। तर्हि स्वरूपप्रणाशः एव, कस्य अचेतनप्रधानस्य अपि स्वरूपप्रणाशः एव। ज्ञायते वा? तथैव यतः अचेतनप्रधानस्य किं स्वरूपं त्वया उच्यते? साम्यावस्था स्वरूपं। तर्हि साम्यावस्था भग्ना चेत् स्वरूपप्रणाशः एव इति आगतम्। इति स्वरूपप्रणाशभयात् परस्परं प्रति अङ्गाङ्गिभावः न स्यात्, अङ्गाङ्गिभावं न कुर्यात्, अङ्गाङ्गिभावं न प्राप्नुयात् एकैकोऽपि गुणः। अन्योपकारकत्वे प्राप्ते इतः परं साम्यावस्था भज्यते खलु अचेतनप्रधानस्य, तन्मा भूत् इति कृत्वा तथैव तिष्ठेत्। बाह्यस्य च कस्यचित् क्षोभयितुः अभावात्
बाह्यस्य कस्यचित् क्षोभयिता नाम परिणामप्रापकः साम्यावस्थाभञ्जकः कश्चन बाह्यः अपेक्षते सः अस्ति वा तव मते नास्ति जीवात्मा इति वक्तव्यं जीवात्मा तु इदानीम् असङ्गतिष्ठति पङ्गुन्धन्यायो न सङ्गच्छते तत्र तु अन्धश्च पङ्गुश्च उभावपि परस्परम् अपेक्षमाणौ अत्र तु परस्पराकाङ्क्षावन्तौ परस्पर आकाङ्क्षावत्वादेव उपकार्योपकारकभावं भजेते अत्र तथा नास्ति बाह्यस्य च कस्यचित् क्षोभयितुः अभावात् कथञ्चित् जीवस्य प्रेरकत्वम् अस्ति इत्युच्यते चेदपि सः ज्ञात्वा प्रेरयितुं न प्रभवति अज्ञत्वात् तस्मिन् समये चेतनत्वमात्रेण न प्रयोजनं सर्वज्ञत्वम् अपेक्षते सर्वज्ञत्वं कस्य जीवस्य नास्ति अचेतनप्रधानस्यैव स्वयं सर्वज्ञत्वम् अस्ति इति न मन्तव्यं तथा उक्तम् ईक्षत्यधिकरणे पूर्वपक्षे सत्त्वात् सञ्जायते ज्ञानं सत्त्वगुणवृत्तयः अचेतनप्रधानस्यैव भवन्ति इति उक्तम् ईक्षत्यधिकरणे तदादाय न वक्तव्यं यतोहि तत्रैव तत् खण्डितं पुरुषप्रतिबिम्बं विना केवलस्य अचेतनप्रधानस्य सर्वज्ञत्वं वा ज्ञत्वमेव न उपपादयितुं शक्यते वृत्तयस्तु तदीयाः सन्तु नाम तावन्मात्रेण न असाक्षिका सत्त्ववृत्तिः इष्यते इति तत्र भाष्यं साक्षिसम्बन्धं विना चेतनपुरुषसम्बन्धं विना तस्य सर्वज्ञत्वं नेष्यते तर्हि कथं सः परिणमते किं कृतः परिणामः तस्य इति तु निरूपयितुं न शक्यते जीवस्यापि सर्वज्ञत्वाभावात् प्रेरकत्वं न घटते कदाचित् तस्य अपेक्षा अस्ति इति भवता वर्ण्यते चेदपि न शक्यते बाह्यस्य च कस्यचित् क्षोभयितुरभावात् गुणवैषम्यनिमित्तः महदाद्युत्पादो न स्यात् गुणवैषम्यकृतः महदाद्युत्पादः महत् अहङ्कारः इत्येवं तत्त्वानाम् उत्पत्तिरेव न स्यात् अन्यथानुमितौ च न्यशक्तिवियोगात् न्यशक्तिवियोगात् इत्यस्ति अथापि स्यात् अन्यथा वयम् अनुमिमीमहे साङ्ख्याः वदन्ति अन्यथानुमितौ इति अन्यथानुमितौ इत्युक्ते एवं नास्ति भोः प्रकारान्तरेण वयम् एकम् अनुमानं करिष्यामः इति किं तत् अथापि स्यात् अन्यथा वयम् अनुमिमीमहे यथा न अयम् अनन्तरो दोषः प्रसज्येत पूर्वोक्तदोषः यथा न प्रसज्येत तथा काञ्चन कल्पनां वयं करिष्यामः न हि अनपेक्षस्वभावाः कूटस्थाश्च अस्माभिर्गुणाः अभ्युपगम्यन्ते प्रमाणाभावात् भवदुक्तरीत्या न अस्माकं सिद्धान्ते गुणाः एते भवन्ति किल ते अनपेक्षस्वभावाः न परन्तु परस्परसापेक्षा एव परस्परम् अपेक्षमाणा एव भवन्ति गुणाः एवञ्च तेषां सर्वथा अनपेक्षस्वभावत्वम् इति नास्त्येव अस्माकं मते इति अनपेक्षस्वभावत्वे किमर्थम् अन्यः अन्यस्य अधीनं गच्छति इत्यस्य उत्तरं न भवति अतः अनपेक्षस्वभावत्वं न वक्तव्यम् पश्यतु तर्हि किं भवति कार्यवशेन तु गुणानां स्वभावः अभ्युपगम्यते गुणानां कस्वभावः इति तु कार्यानुसारेण अङ्गीकर्तव्यं तथैव अङ्गीकृतं च यथा यथा कार्योत्पादः उपपद्यते तथा तथा एतेषां स्वभावः अभ्युपगम्यते यादृशस्वभावे कल्पिते कार्योत्पत्तिः सम्भवति वर्णयितुं शक्यते तादृशस्वभावः अचेतनप्रधानस्य न गुणानां कल्पयामः चलं गुणवृत्तम् इति च अस्ति अभ्युपगमः चलं गुणवृत्तम् इति च अस्ति अभ्युपगमः तत्र रत्नप्रभायामस्ति न चैवम् अपसिद्धान्तः कार्यानुसारेण गुणस्वभावस्वीकारादित्याह चलं गुणवृत्तमिति पूर्वसूत्रोक्त अङ्गाङ्गित्वानुपपत्तिदोषाभाव तावदेव तस्य अर्थः न लिखितः चलम् इत्युक्ते चलनस्वभावं गुणवृत्तं गुणाः इत्येव गुणानां स्वभावः गुणवृत्तं चलम् इति वयम् अभ्युपगच्छामः
तस्मात् साम्यावस्थायामपि वैषम्योपगमयोग्या एव गुणाः अवतिष्ठन्ते। वैषम्यं प्राप्तुं योग्याः वैषम्योपगमयोग्याः एव गुणाः तिष्ठन्ति। यद्यपि तस्मिन् समये वैषम्यं नास्ति प्रलयावस्थायां, परन्तु वैषम्यप्राप्तियोग्यत्वं केषां वर्तते? गुणानां वर्तते एव। कदा? साम्यावस्थायामपि। आम्, एवं तथैव अस्ति, योग्यत्वमस्ति, शक्तिः इत्यादिकम् उक्तम्। आम्, एवमपि प्रधानस्य इदानीं सूत्रं व्याख्यायते। अन्यथानिमितौ इति जातम्। अन्यथानिमितौ च न्यशक्तिवियोगात् इत्यस्य न्यशक्तिवियोगात् इति खण्डनं। इदानीं गुणाः परस्पर अङ्गाङ्गिभावप्राप्तियोग्याः सृष्टिकारणत्वात् इत्येवं कर्तव्यं। तद्दृष्ट्वा इदमनुमीयते इति किल उक्तम्। गुणवृत्तं चलम् इति अस्ति, दृष्टान्तो न इति अस्ति, अस्माकम् अभ्युपगमो वर्तते, तावदेव वस्तुस्थितिरुक्ता। तस्मात् साम्यावस्थायामपि वैषम्योपगमयोग्या एव गुणा अवतिष्ठन्ते इति। एवमपि अन्यथानिमितौ च इत्यस्य एवमपि खण्डनं क्रियते। प्रधानस्य न्यशक्तिवियोगात् रचनानुपपत्त्यादयः पूर्वोक्ता दोषास्तदवस्था एव। न्यशक्तिवियोगात्, न्यशक्तिरहितत्वात् इत्यर्थः। न्यशक्तिः सर्वज्ञत्वं तस्य नास्ति। न्यशक्तिवियोगात् तत् तव मतेन अङ्गीकृतं। न्यः इति पुरुषः उच्यते, न तु अचेतनप्रधानम्। एवमपि प्रधानस्य न्यशक्तिवियोगात् रचनानुपपत्त्यादयः दोषाः पूर्वोक्ताः तदवस्था एव। न्यशक्तिमपि त्वनुमिमानः यदि एतद्दोषपरिहाराय कार्यानुसारेण अचेतनप्रधानस्य न्यशक्तिरप्यस्ति। विंशत्यधिकरणे उक्तं खलु, सत्त्वगुणः तस्य स्वभावः वर्तते, सत्त्वस्यैव परिणामः ज्ञानं, तर्हि तदप्यस्ति इति उच्येत। न्यशक्तिमपि अनुमिमानः यदि त्वं स्याः तर्हि प्रतिवादित्वान् निवर्तेत। अस्मात् विचारादेव त्वया बहिर्गन्तव्यं भविष्यति। कुतः? प्रतिवादित्वात्। नावगतं वा? वादी प्रतिवादी जातः इदानीम् अस्मत्पक्षे प्रविष्टः इति। वादिनस्तव प्रतिवादित्वम् आगतम् इत्येव। न्यशक्तिमपि तु अनुमिमानः प्रतिवादित्वात् निवर्तेत। ममैव पक्षः स्वीकृतः, इतः परं किमर्थं वादः कर्तव्यः इति निवर्तेत। चेतनम् एकम् अनेकप्रपञ्चस्य जगतः उपादानम् इति ब्रह्मवादप्रसङ्गात्। पश्यन्तु, चेतनम् एकम् अनेकप्रपञ्चस्य जगतः उपादानं। न्यशक्तिः स्वीकृता इत्यस्य अर्थः कः? चेतनत्वम् अङ्गीकृतम् इत्यर्थः। तर्हि अचेतन इति उपपदं त्यक्तव्यम्। अचेतनप्रधानं न, चेतनप्रधानं जातम् इदानीं। तदेकं खलु? एकं। सम्यगेव। तर्हि अस्माकमेव अयं वादः। चेतनम् एकम् अनेकप्रपञ्चस्य जगतः उपादानम् इति ब्रह्मवाद एव त्वया स्वीकृतः स्यात्। वैषम्योपगमयोग्या अपि गुणाः साम्यावस्थायां निमित्ताभावान् नैव वैषम्यं भजेरन्। पश्यन्तु, अतः किम् आलोचनीयं? वैषम्योपगमयोग्यत्वमस्तु गुणानां, तथापि योग्यतायां सत्यामपि साम्यावस्थायां किञ्चित् निमित्तं विना वैषम्यं भवति वा? मृदः घटाकारेण परिणममानयोग्यत्वमस्ति, तावतापि एवमेव अवस्थितं सत् स्वयमेव परिणामो न भवति। तर्हि अपेक्षते इत्येवं साम्यावस्थायां निमित्ताभावान् नैव वैषम्यं भजेरन्। भजमाना वा यदि तथापि भजेरन्, बाह्यं निमित्तम् अनपेक्ष्यापि यदि वैषम्यं भजेरन्, तदा निमित्ताभावाविशेषात् सर्वदैव वैषम्यं भजेरन् इति प्रसज्यते एव अयम् अनन्तरोपि दोषः। तन्मास्तु, अद्वितीयत्वं न स्वीकृतं, परन्तु अस्मिन् विषये यः अस्माकं वादः सः स्वीकृत एव स्यात्।
सः स्वीकृत एव खलु स्यात्। एकं जगत्कारणं जगदुपादानम् एकं चेतनं एवम् इति तु स्वीकृतमेव स्यात्। स एव दोषः। तत् यस्मिन् अंशे इदानीं विवादः प्रचलति अद्वितीयत्वांशे विवादो नास्ति किल। इदानीम् एकं जगदुपादानं चेतनमिति कथम् इति पृष्ट्वा विवादः प्रचलति। अस्यां कथायां या विप्रतिपत्तिः तस्यां विप्रतिपत्तौ अस्माकं या कोटिः सा एव त्वया स्वीकृता स्यात् इत्येव। सर्वं मिलित्वा चिन्त्यते इति नास्ति। निमित्तकारणं तदेव न ज्ञायते, आलोचनीयं। पुरुषाः इति उच्यते, पुरुषसंयोगः इति उच्यते। तेन किम् उच्यते इत्युक्ते पुरुषसंयोगः। पुरुषसंयोगो नाम जीवात्मनां कर्मवतां कर्मादृष्टवतां जीवात्मनाम् अचेतनप्रधानेन सह सम्बन्धः, इदमेव निमित्तकारणम् इति वक्तव्यं। तत्रैव अस्माभिः प्रश्नः कृतः। भवन्तु जीवात्मानः अनादिसंसारात् आर्जित अदृष्टवन्तः भवन्तु नाम, तथापि ते तस्यां दशायां ज्ञानवन्तो वा न वा इति प्रश्नः। ज्ञानवन्तः इत्युक्ते कथं? ज्ञानस्वरूपत्वम् अन्यत्, ज्ञानवत्वम् अन्यत्। स्वकीयकर्मविषयकज्ञानवत्वं तत् कथं जातं तस्य उपायो नास्ति। तर्हि कथं सः प्रेरयेत् अचेतनप्रधानम्? अतः सः प्रेरयति इति तेन वक्तुं न शक्यते। स्वयमेव अचेतनप्रधानं प्रवर्तते इति वक्तव्यं। तत्र दृष्टान्तो नास्ति लोके, तावदेव। ज्ञानस्वरूपत्वम् अङ्गीकृतं पुरुषस्य स्वप्रकाशत्वम् अङ्गीकृतं। तावता किं प्रयोजनं? कर्मज्ञत्वं न भवति, स्वकीयकर्मप्रकाशकत्वं न भवति, न वक्तुं शक्यते। सर्वज्ञत्वम् अस्ति वा? सर्वज्ञत्वं जीवस्य अस्ति इत्युक्ते अनुभवविरोधः। इदानीं नास्ति चेत् तदानीमपि नास्ति। ज्ञानवत्वाय अन्तःकरणवृत्तिरपेक्षते। ज्ञानवत्वं निरूपयितुं जीवस्य, एवं खलु? ज्ञानस्वरूपत्वं निरूपयितुम् अन्तःकरणवृत्तेरपेक्षा नास्ति। ज्ञानवत्वं निरूपयितुं यत्किञ्चित् ज्ञानवत्वं वा अन्यथानुपत्या सृष्टेः पूर्वं जीवस्य स्वकीयकर्मज्ञानमस्ति इति अनुमानं कुर्मः। भवतु अनुमानं खलु, अपेक्षानुसारेण तदपि करिष्यामः इति कश्चित् साङ्ख्यो वदेत् चेत् सः कथं प्रतिरोद्धव्यः? स्वकीयकर्मज्ञानं स्वकीयपुण्यापुण्यज्ञानम् एकैकस्यापि जीवस्य सृष्टेः पूर्वं वर्तते इति कश्चित् कल्पयेत्। कल्पनायाः निरङ्कुशत्वात् कल्पयेदपि, परन्तु कल्पयितुं न शक्यते इति वक्तव्यं। कुतः? इदञ्च ज्ञानवत्वं स्वकीयकर्मविषयकज्ञानवत्वं वक्तव्यं। तच्च ज्ञानवत्वं कथं तस्य? अन्तःकरणवृत्त्या इति वक्तव्यम्। अन्तःकरणवृत्तिः कस्मात्? अन्तःकरण उत्पत्तेः पूर्वं कथं भवति अन्तःकरणवृत्तिः? अचेतनप्रधानस्य परिणामो एव न जातः। तस्यां दशायां पुरुषस्य अन्तःकरणवृत्तिः कथं? किमपि नास्ति। तस्यां दशायां सृष्टिः निरूपयितुं न शक्यते इत्येव। विप्रतिषेधाच्चासमञ्जसं परस्परविरुद्धश्चायं साङ्ख्यानामभ्युपगमः। साङ्ख्यानां मतं यदस्ति तत् परस्परविरुद्धमेव प्रतीयते। विप्रतिषेधात् परस्परविरोधात् इत्यर्थः। असमञ्जसं साङ्ख्यदर्शनं। कुतः? तत्र उपलब्धां साङ्ख्यकारिकाम् आदाय उच्यते। क्वचित् सेन्द्रियाण्यनुक्रमन्, क्वचित् सप्तेन्द्रियाण्यनुक्रामन्ति, क्वचित् एकादश, तथा क्वचिन् महतस्तन्मात्रसर्गम् उपदिशन्ति, क्वचित् अहङ्कारात्, तथा क्वचित् त्रीण्यन्तःकरणानि वर्णयन्ति, क्वचित् एकम् इति। तत्र तत्त्वानां वर्णने किमपि एकरूपता न दृश्यते भवदीयग्रन्थेषु इति। प्रायेण साङ्ख्यकारिकायामेव ईषदीषत् इतस्ततः वैषम्यं द्रष्टुं शक्यते। तत्तु तत्त्वकौमुदीकाराः कथञ्चित् समर्थयन्ति तावदेव। वैषम्यं तु वैषम्यमेव, यथाशक्तिसमर्थनं कुर्वन्ति तावदेव। अतः एवं रीत्या तत्त्ववर्णने अपि एकरूपता न दृश्यते। तस्मात् तावदेव विप्रतिषेधो वर्तते इति। प्रसिद्ध एव तु श्रुत्या ईश्वरकारणवादिन्या विरोधः, तदनुवर्तिन्या च स्मृत्या। श्रुत्या स्मृत्या च भवन्मतस्य विरोधस्तु महता प्रपञ्चेन उक्तः।
तस्मात् अपि असमञ्जसं साङ्ख्यानां दर्शनम् इति समापितम्। इदानीं सः अस्मान् पृच्छति, तर्हि तव दर्शनं सम्यक् वा इति। अस्माकमुपरि अनेके दोषाः त्वया आपाद्यमानाः वर्तन्ते। यदा परदूषणं क्रियते तदा स्वस्य का स्थितिः इति आलोचनीयं खलु। स्वस्य का स्थितिः इति आलोच्य खलु परस्य दूषणं कर्तव्यम्। अन्यथा तवापि तुल्यम् इति वदिष्यति। एवं नास्ति वा? एतदालोच्यते चेदेव बहुविधं परदूषणं निवर्तते लोके। तदानीम् अस्माकं दर्शने का स्थितिः इति पर्यालोच्यमाने तत्रापि एवं क्लेशो वर्तते इति सः चिन्तयति। किं भवति? अस्माकं इदानीं मायायाः जगदाकारेण परिणामः अपेक्षते। तर्हि तस्याः मायायाः प्रवर्तकः कः? प्रवर्तको नाम प्रेरकः कः? जीवो वा ईश्वरो वा? जीव इति वक्तुं न शक्यते। जीवस्य तस्मिन् समये ज्ञानित्वाभावात् ज्ञानवत्वाभावात् तर्हि ईश्वर इति वक्तव्यम्। ईश्वरश्च मायावृत्त्या सर्वज्ञः भवति, ज्ञानवान् भवितुमर्हति। स तु मायां प्रेरयति सृष्ट्यर्थम् इति सम्यगेव अस्माभिः सम्यगेव उच्यते खलु। इत्युक्ते तथा न, तव मते अपि एक एव खलु परमात्मा। जीवात्मा इति तद्भिन्नः कश्चित् पदार्थो नास्ति। जीवस्यैव ईश्वरत्वम् अथवा ईश्वरस्यैव जीवभावेन स्थितिः इति वक्तव्यं। तर्हि एक एव परमात्मा स्वकीयां मायां प्रपञ्चाकारेण परिणमय्य तत्र जीवभावेन प्रविश्य संसारसुखं वा दुःखं वा अनुभूय तत्र वैराग्यं प्राप्य शास्त्राचार्यादि उपदेशद्वारा तत्त्वज्ञानं प्राप्य मुक्तो भवति इति। इयमेव खलु अद्वैतकथा नाम। एतत् सर्वं किमर्थं? तदेव एतत् सर्वं किमर्थम् इति पृष्टे सर्वदा अद्वैतिनोपि मध्ये मध्ये मुह्यन्ति अस्माभिः किं वक्तव्यम् इति। तत्र एवम् उपनिषत्सु वर्णनमपि द्रष्टुं शक्यते। एक एव परमात्मा स्वाविद्यया जीवभावम् आपन्नः इत्युच्यते खलु। तत्रैव प्रष्टव्यं किमर्थं जीवभावम् आपन्नः? किमर्थं जीवभावम् आपन्नः? कर्मानुरोधात्। कस्य? जीव एव किमर्थम् आगतः? जीव एव किमर्थम् आगतः? अतः किं वक्तव्यम्? अनादि अत्र जीवभावस्तु आगतः इति अर्थो नास्ति। कदाचित् आगतः इति नास्ति जीवभावः। जीवस्य अनादित्वात्, जीवेश्वरयोरुभयोरपि अनादित्वात्। तस्मात् परमार्थदशां व्यवहारदशां च मिश्रीकृत्य न प्रष्टव्यं, नैव चिन्तनीयं। परमार्थदशायाम् एकात्मवादः। परमार्थदशायां नाम किं? परमार्थतः इति। परमार्थदशा इति कश्चन कालो न। वस्तुगत्या एकात्मवादः। तदानीं तर्हि कथं सृष्टम् इति प्रश्नः एव नास्ति। व्यवहारदशाम् आलोच्य भवतां प्रश्नश्चेत् तत्र जीवः अन्यः, ईश्वरः अन्यः। जीवीयं कर्मादृष्टम् अनादिकालात् वर्तते। किमर्थम् ईश्वरः स्वाविद्यया जीवभावम् आपन्नः इति प्रश्नो नास्ति। कदा अयं प्रश्नः स्यात्? यदि कदाचित् मध्यकाले परमात्मनः जीवभावापत्तिरूप मया उक्ता चेत्, तथा नास्ति। तत्त्वं सम्यक् अवधारयतु। जीवः ईश्वरः इति व्यवहारदृष्ट्या चेत् सर्वदा वर्तते एव, अनादिकालात् वर्तते। ईश्वरस्य माया वर्तते, जीवस्य अविद्या वर्तते। अथवा एक एव पदार्थः भवतु, माया अविद्या इति नामभेदेन व्यवह्रियते। जीवस्य मोहकत्वात् अविद्या, ईश्वरस्य जगत्कारणत्वनिर्वाहकत्वात् माया इत्येवं रीत्या अस्माकं प्रक्रियायां क्लेशो नास्ति इति दृष्टिद्वयभेदेन वयं व्यवस्थापयामः। तत्रापि व्यावहारिकदशायां परमेश्वरस्य प्रवर्तकत्वं, सः सर्वज्ञः। किमर्थं परमेश्वरः उदासीनः? सर्वज्ञोपि सः उदासीनः खलु। किमर्थं मायां प्रवर्तयति? जीवस्य कृते। जीवः परमेश्वर एव खलु। न, जीवस्तु न परमेश्वरः। इदानीं जीवः परमेश्वरः इति आलोचितं चेत् तत्त्वमसि वाक्यार्थः त्वया अवगतः, तर्हि इतः परं सृष्टिविषये प्रश्नः एव न कर्तव्यः। अतः इदानीं जीवस्तु परमेश्वर एव खलु इति न प्रष्टव्यं। जीवो वर्तते, तस्य आदृष्टं वर्तते, तदनुसारेण प्रवर्तयति, व्यावहारिकसत्यं। तस्मात् एवं विभागेन वयं शास्त्रप्रक्रियां व्यवस्थापयामः इति कृत्वा
अनादित्वं सम्यक् अन्तः न प्रविशति इति भवान् वदति। सादित्वम् अन्तः प्रविशति वा? भवता उभयथा न वक्तव्यं। सादित्वम् अन्तः प्रवेशयतु एकवारं, तत्र क्लेशः अनुभूयते चेत् तद् अनादित्वं स्वयमेव अन्तः प्रविशति। सादित्वस्य अन्तःप्रवेशनाय भवतां क्षणं यत्नः क्रियताम्। गतं तावत् तदेव जातं जातं प्रमाणेन यद् निरूपयितुं न शक्यते तद् नास्ति इत्येव खलु शास्त्रमर्यादा। यत् प्रमाणेन न निरूपयितुं शक्यते तद् नास्ति। शशशृङ्गं प्रमाणेन निरूपयितुं न शक्यते, नास्ति, तावदेव। कस्यचित् शशशृङ्गविषयक बहुवारम् आलोचनेन वासना काचन जाता, शशशृङ्गं नास्ति इति मया विश्वसितुं न शक्यते इत्युक्ते निरूप्यतां प्रमाणेन। तर्हि सादित्वं निरूपयितुं भवता क्षणमात्रं यत्नः कृतश्चेत् झटिति अनादित्वं प्रविशति, तावदेव। अस्तु, अत्र पठामः। इदमेव इदानीं तत्र प्रकारान्तरेण मया उक्तः विषयः प्रकारान्तरेण अत्र विचार्यते। अत्राह ननु औपनिषदानाम् अपि असमञ्जसमेव दर्शनं तप्यतापकयोर्जात्यन्तरभावानभ्युपगमात्। तप्यतापकयोर्जात्यन्तरभावानभ्युपगमात् अयं शब्दस्तु योगशास्त्रात् गृहीतः प्रायेण। तप्यतापकभावः इति तत्रैव व्यवहारः वर्तते। तप्यतापकभावो नाम किमपि नास्ति, तप्यः भवति। तप्यो नाम पीड्यः, तापः नाम पीडकः। कश्चित् संसारं त्यक्त्वा मोक्षम् अनुसरति इत्यस्य कोऽर्थः संसारतापवशात् इति खलु वक्तव्यं। तर्हि मम अयं संसारः मम तापकः वर्तते, अहं च संसारेण तप्यः अस्मि। एवञ्च संसारः तापकः, अहं च तप्यः इति वक्तव्यम्। अनयोः सम्बन्धं घटयति कश्चित् अन्यः सर्वज्ञः इति खलु वक्तव्यं। तत्र तप्यतापकयोः किं स्वरूपं? तप्यतापकौ संसार नाम भोग्यप्रपञ्चः भोक्तृप्रपञ्चश्च, भोग्यभोक्तारौ इत्यर्थः। भोग्यभोक्तारौ परमात्मा भिन्नौ खलु इति एकमेव तत्त्वं तव मते? तावदेव। भोक्त्रापत्तेरविभागश्चेत् इति पृष्टं किल, तद्वदेव अयं प्रश्नः। तप्यतापकयोः जात्यन्तरभावानभ्युपगमात्। एकं हि जात्यन्तरभावो नाम पृथक् पदार्थत्वानभ्युपगमात्। जीवः न पृथक् पदार्थः, परमात्मा एव। प्रपञ्चोऽपि न पृथक् पदार्थः इति। एकं हि ब्रह्म सर्वात्मकं सर्वस्य प्रपञ्चस्य कारणम् अभ्युपगच्छताम्। एकस्यैव आत्मनः विशेषौ तप्यतापकौ। तस्यैव ब्रह्मणः जीवः इति कश्चन विशेषः, प्रपञ्चः इति अन्यः कश्चन विशेषः इत्यागतम् औपनिषदे दर्शने। विशेषौ तप्यतापकौ। एकमेव ब्रह्म प्रपञ्चाकारेण स्थितं, प्रपञ्चाकारेण स्थितम्, इदमेव प्रपञ्चकारणत्वम् इति उच्यते, तावदेव। एकमेव ब्रह्म इदानीं मायया प्रपञ्चाकारेण स्थितं, माया अपि तदभिन्ना एव। एवं खलु तव दर्शनम् इति। तप्यतापकौ विशेषौ तप्यतापकौ न जात्यन्तरभूतौ इत्यभ्युपगन्तव्यं स्यात्। यदि च एतौ तप्यतापकौ एकस्य आत्मनः विशेषौ स्याताम्। एकस्य आत्मनः इत्युक्ते एकस्य परब्रह्मणः इमौ भोग्यभोक्तारौ, भोग्यः भोग्यप्रपञ्चः भोक्तृप्रपञ्चश्च एकस्यैव ब्रह्मणः विशेषौ स्याताम्। स ताभ्यां तप्यतापकाभ्यां न निर्मुच्यते इति तापोपशान्तये सम्यक् दर्शनम् उपनिषच्छास्त्रम् अनर्थकं स्यात्। इत्युक्ते तापनिवृत्तिरेव कदापि न भवति अस्यैव ब्रह्मणः एतौ विशेषौ चेत्। अस्मात् विशेषात् कदापि न निवर्तते। आत्मनः एव तप्यतापकभावस्तु स्वाभाविकः इत्युच्यते चेत्, यदि च एतौ तप्यतापकौ एकस्यैव आत्मनः विशेषौ स्यातां, विशेषो नाम वास्तविकौ विशेषौ स्यातां, सः ताभ्यां तप्यतापकाभ्यां न निर्मुच्यते इति तापोपशान्तये सम्यक् दर्शनम् उपनिषच्छास्त्रम् अनर्थकं स्यात्। यतः तापनिवृत्तिरेव कदापि न भवति इति। न हि औष्ण्यप्रकाशधर्मकस्य प्रदीपस्य तदवस्थस्यैव ताभ्यां निर्मोक्षः उपपद्यते इति। औष्ण्यप्रकाशधर्मकः प्रदीपः, तर्हि प्रदीपस्य औष्ण्यं तापश्च स्वभावतः भवत्येव, स्वस्वभावात् स्वस्य मोक्षो नास्ति।
स्वस्वभावात् स्वस्य मोक्षो नास्ति इति आदाय पृच्छति। इदानीं ब्रह्मणः तप्यतापकभावस्तु स्वभावः इत्युच्यते चेत् तप्यतापकभावापन्नाद् अस्मात् प्रपञ्चात् तस्य निर्मुक्तिरेव न भवति तावदेव उक्तं। योऽपि जलतरङ्गवीचीफेनाद्युपन्यासः तत्र कृतः भोक्त्रापत्तेरविभागश्चेत् स्यात् लोकवत् इत्यत्र वीचीतरङ्गादिन्यायेन किञ्चित् भवता उपपादनं कृतं तथापि योऽपि जलतरङ्गवीचीफेनाद्युपन्यासः तत्रापि जलात्मनः एकस्य वीच्यादयो विशेषाः आविर्भावतिरोभावरूपेण नित्याः एव इति समानो जलात्मनो वीच्यादिभिर्निर्मोक्षः अनिर्मोक्षः वीच्यादिभावस्तु तत्र स्वाभाविकः। अत एव वीचीतरङ्गादिभ्यः तस्य निर्मोक्षो नास्ति, सर्वदा एवमेव भवति तत् इत्येव स्यात्। प्रसिद्धश्चायं तप्यतापकयोः जात्यन्तरभावो लोके। पश्यन्तु, लोके वस्तुगत्या तप्यतापकयोः भावः प्रसिद्धः। अत एव एकात्मदर्शनं प्रत्यक्षविरुद्धम् इति। एकात्मदर्शने तप्यतापकौ एकस्यैव आत्मनः अवस्थाविशेषौ इत्युक्तम्। इदं विरुद्धं। तप्यतापकयोः लोके पृथक्पदार्थत्वं प्रसिद्धं वर्तते। प्रसिद्धश्चायं तप्यतापकयोर्जात्यन्तरभावो लोके तथा हि अर्थश्च अन्योन्यभिन्नौ लक्ष्येते। अर्थः अयम् अर्थः, अहम् अर्थी, एतद् अर्थयामि अहम् इति। अर्थी च अर्थश्च अन्योन्यभिन्नौ लक्ष्येते। यद्यर्थिनः स्वतः अन्यः अर्थो न स्यात्, यस्य अर्थिनः यद्विषयम् अर्थित्वं स तस्य अर्थः। एवं खलु, यस्य अर्थिनः यद्विषयकम् अर्थित्वं सः तस्य अर्थः इत्युच्यते। एवं खलु, तत्र जलतरङ्गबुद्बुदन्यायोपि न पर्याप्तः इति। जलस्यैव अवस्थाविशेषः सः। इदानीं वस्तुतः पृथक् पदार्थत्वं नास्ति खलु, तरङ्गबुद्बुद आदीनां वस्तुतः पृथक् पदार्थत्वं नास्ति। तरङ्गबुद्बुदयोरपि विचार्यमाणे नास्ति इत्यायाति। जलदृष्ट्या नास्ति खलु, तदपि न भवेत्। वस्तुतो भिन्नत्वं वक्तव्यमिति, वस्तुतो भिन्नत्वं वक्तव्यम् इति उच्यते। अर्थी च अर्थश्च अन्योन्यभिन्नौ लक्ष्येते। यद्यर्थिनः स्वतः अन्यः अर्थो न स्यात्, यस्य अर्थिनः यद्विषयम् अर्थित्वं स तस्य अर्थः नित्यसिद्धः एव इति। तस्य तद्विषयम् अर्थित्वं न स्यात्। किमुक्तं? यस्य अर्थिनः यः अर्थः सः नित्यसिद्धः एव। कुतः? सर्वोपि अस्य परिणामः खलु इति कृत्वा। तर्हि तस्य तद्विषयकम् अर्थित्वमेव न स्यात्। यथा प्रकाशात्मनः प्रदीपस्य प्रकाशाख्यः अर्थः नित्यसिद्धः एव इति न तस्य तद्विषयकम् अर्थित्वं भवति। अप्राप्ते ह्यर्थे अर्थिनः अर्थित्वं स्यात् इति। इदं सर्वं कथम् आपाद्यते इत्युक्ते, जीवस्य अर्थित्वं वक्तव्यं भवता। जीवस्य कथम् अर्थित्वम् इत्युक्ते, ईश्वरपरिणामेषु कुत्रचित् ईश्वरपरिणामो नाम ईश्वरीयमायापरिणामाः अनेके वर्तन्ते। तेषु मध्ये कश्चित् पदार्थः मम अपेक्षते इति मम अर्थित्वं वक्तव्यम्। अहं कः तर्हि? भोक्ता। अहमपि ईश्वर एव खलु। तर्हि ममैव कश्चित् परिणामविशेषः मम अपेक्षते। तर्हि ममैव परिणामविशेषे मम स्वातन्त्र्यं नास्ति वा? ईश्वरेण रूपेण स्वातन्त्र्यमस्ति मम। तर्हि ईश्वरं रूपमादाय पृच्छति। सर्वम् एकं खलु इति मत्वा आपादत एव अद्वैतप्रक्रियाम् अनालोच्य पृच्छति। परन्तु प्रश्नः एवं योजनीयः, तथा अर्थस्य अपि अर्थत्वं न स्यात्, एवञ्च अर्थिनः अर्थित्वमपि न स्यात्, अर्थस्य अर्थत्वमपि न स्यात् इति उच्यते। अर्थिनः अर्थित्वं न स्यात् कुतः इत्युक्ते, एवं रूपेण ईश्वराभिन्नरूपेण तस्य सर्वार्थसम्बन्धस्य प्रागेव सिद्धत्वात् ईश्वरस्य यथा अर्थित्वं नास्ति तदभिन्नस्य जीवस्यापि अर्थित्वं न भवति इति। एवम् अर्थस्य अर्थत्वमपि न स्यात् इति अग्रे तुल्यन्यायेन तावदेव। यथा तथा अर्थस्यापि अर्थत्वं न स्यात्। यदि स्यात्
सर्वार्थत्वमेव स्यात् तदा स्वार्थत्वमेव स्यात् यदि स्यात् स्वार्थत्वमेव स्यात् न चैतदस्ति इत्युक्ते अर्थः अर्थस्य कृते यदि स्यात् ईश्वरस्य कृते इति तु न भवति तर्हि अर्थः किमर्थं कस्य कृते स्वस्यैव कृते इति एतद् लोकविरुद्धम् इति स्वार्थत्वमेव स्यात् न चैतदस्ति सम्बन्धिशब्दौ ह्येतौ अर्थी च अर्थश्च इति द्वयोश्च सम्बन्धिनोः सम्बन्धः स्यात् न एकस्यैव द्वयोः सम्बन्धिनोः खलु सम्बन्धो भवति एकस्यैव सम्बन्धः वक्तुं शक्यते वा इदानीं तव मते कथमस्ति अर्थी अर्थः सर्वम् एकमेव इति भोक्त्रापत्त्यधिकरणे यथा पूर्वपक्षः कृतः तदेव विस्मृत्य इव पुनः पृच्छति नाम तत्र कृतां व्यवस्थां अनालोच्य अथवा तस्यां व्यवस्थायां तृप्तिम् अप्राप्य अथवा तस्याः व्यवस्थायाः मूलम् अज्ञात्वा पृच्छति तावदेव तस्मात् विद्वानेव तस्मात् भिन्नावेव अर्थार्थिनौ तथा इत्युक्ते अर्थार्थिनौ भिन्नावेव इति अवश्यं वक्तव्यम् अर्थश्च अन्यः अर्थी च अन्यः तस्मात् जलतरङ्गबुद्बुदादि व्यवस्थापनं न पर्याप्तम् इति अत्यन्तभिन्नत्वं वक्तव्यं तस्मात् भिन्नावेतौ अर्थार्थिनौ तथा अनर्थिनौ अपि अर्थार्थिनौ यथा भिन्नौ तथा अनर्थिनौ अनर्थः अतः अर्थी इत्युक्ते अर्थं इच्छति इति अर्थी अनर्थी इत्युक्ते अर्थं इच्छति इति अनर्थं इच्छति इति अनर्थी इति न एवम् अनर्थवान् इत्यर्थः तावदेव अनर्थं प्राप्नोति सः अनर्थी अयम् अनर्थः तं प्राप्नोमि इति अहम् अनर्थी इति अनर्थः अस्य अस्ति इति अनर्थी तावदेव एतौ अपि अनर्थिनौ अपि पश्यन्तु अर्थिनः अनुकूलः अर्थः प्रतिकूलः अनर्थः ताभ्याम् एकपर्यायेण ताभ्याम् एकः इत्यस्ति वा सम्यक् अत्र दोषेण मुद्रितम् एकः पर्यायेण उभाभ्यां सम्बध्यते तत्र अर्थस्य अल्पीयस्त्वात् भूयस्त्वाच्च अनर्थस्य उभावपि अर्थानर्थौ अनर्थ एव इति तापकः सः उच्यते पश्यतु अयं विशेषः मोक्षशास्त्रे तापकः इति सर्वं मम तापकं संसारे यत्किञ्चिदस्ति तत्सर्वं मम तापकम् इति यः मन्यते स एव संसारं निवृत्तिमिच्छति संसारे किञ्चिदस्ति तद् मम अनुकूलं किञ्चित्तु मम प्रतिकूलम् एतावदेव भवान् मन्यते तर्हि प्रतिकूलं परित्यज्य अनुकूलं स्वीकर्तुमेव इच्छति तर्हि संसार अनुवृत्तिरेव सः न मुमुक्षुः कः तर्हि मुमुक्षुः इत्युक्ते सर्वं संसारे तापकमेव मम अहं संसारे विद्यमानेन सर्वेणापि विषयेण तप्यः इति मन्यते तर्हि मम इदं तप्यत्वं किं कृतम् इति सः पर्यालोचयति तेन तत्र अविद्यां निवर्तयितुं मोक्षम् इच्छति अविद्यां निवर्त्य मोक्षम् इच्छति परन्तु कथं सर्वं लोके सर्वमपि तापकं भवति वा इत्युक्ते प्रायेण भवति इति तद् निरूपयति अर्थिनः अनुकूलः अर्थः प्रतिकूलः अनर्थः ताभ्याम् एकपर्यायेण उभाभ्यां सम्बध्यते एकः पर्यायेण उभाभ्यां सम्बध्यते युगपद् उभाभ्यां सम्बन्धः न भवति एकः तप्यः जीवात्मा क्रमेण एकवारम् अर्थेन सम्बन्धो भवति अनन्तरम् अनर्थेन सम्बन्धो भवति पुनः अर्थेन सम्बन्धो भवति इत्येवं रूपेण संसारम् अनुभवति तत्र अर्थस्य अल्पीयस्त्वात् अर्थः अल्पीयान् अनर्थाः भूयांसः अर्थोपि अन्यया रीत्या अनर्थमेव जनयति इति वर्तते एवं यदा आलोचयति तर्हि किमपि मास्तु इति कस्यचित् विचारः जायते स एव खलु मुमुक्षुः इति वक्तव्यं तदुच्यते अल्पीयस्त्वात् भूयस्त्वाच्च अनर्थस्य उभयमप्यर्थानर्थौ अनर्थ एव इति सर्वमपि दुःखं विवेकिनः इति योगसूत्रं सर्वमपि दुःखं विवेकिनः इति एवं विवेके प्राप्ते इदानीं लौकिकदृष्ट्या सुखजनकम् इति किञ्चित् दृश्यते
तदपि मास्तु तदपि प्रकारान्तरेण पर्यालोच्यमाने दुःखजनकमेव भवति इत्येवं सः सर्वं संसारं परित्यक्तुमिच्छति यः अनया दृष्ट्या तर्हि संसारनिवृत्त्यर्थं यतमानस्तु एतादृशो वक्तव्यः अर्थानर्थौ अनर्थ एव इति तापकः सः उच्यते सः संसारः तापकः तप्यं प्रति मां प्रति तापकः इत्युच्यते तप्यस्तु कः तप्यस्तु पुरुषो यः एकः पर्यायेण उभाभ्यां सम्बध्यते इति तयोस्तप्यतापकयोः एकात्मतायां मोक्षानुपपत्तिः एवञ्च ज्ञातं खलु तप्यस्तु पुरुषो यः एकः पर्यायेण उभाभ्यां सम्बध्यते इति तयोः तप्यतापकयोः भिन्नात्मता वक्तव्या स्वरूपेण भेदो वक्तव्यः इदानीं भवदुक्तरीत्या चेत् एकस्यैव पदार्थस्य सर्वेप्येते विशेषाः इति आयातं तर्हि मोक्षानुपपत्तिः जात्यन्तरभावे तु जात्यन्तरभावे नाम पदार्थान्तरत्वकल्पने तप्यस्तु पुरुषः भोः जीवः इति भवता उच्यते जीवात्मा तु एको न अनेके वर्तन्ते इति भवतां कथनं तद् असङ्गतं तर्हि यदि अनेके वर्तन्ते तर्हि परमात्मैक्यं कथं इदानीम् इदं प्रश्नः अयं कथं योजनीयः परमार्थदृष्टिं परित्यज्य योजनीयः परमार्थदृष्टिं व्यवहारदृष्टिं च मिश्रीकृत्य पृच्छति चेत् कथं भवति तद्वत् अयं प्रश्नः तावदेव तथा अस्माकं वास्तविकाभिप्रायस्तु इदानीं न स्वीकर्तव्यः सः कथं पृच्छति इति अवगन्तव्यं तावदेव जीवात्मा तु अनेकः इति भवता वक्तुं न शक्यते जीवात्मपरमात्मनोरेकत्वात् तर्हि परमात्मा एव जीवात्मा तर्हि परमात्मा एव तप्यः इति वक्तव्यं तन् निरूपयितुं शक्यते वा न शक्यते परमात्मा एव तप्यश्चेत् तापकः कः सोऽपि परमात्मन एव विशेषः जातिपदार्थान्तरं नास्ति इदं सर्वम् एकमेव अद्वितीयम् इति पक्षे स्थितः भवान् इति तावन्मात्रेण प्रश्नः जात्यन्तरभावे तु तत्संयोगहेतु परिहारात् स्यादपि कदाचित् मोक्षोपपत्तिः इति इत्युक्ते कथञ्चित् क्लेशः अस्माकं मते स्यात् तथापि कथञ्चित् अस्माभिरुपपादयितुं शक्यते कथं जात्यन्तरभावे तु परिहारात् स्यादपि कदाचित् मोक्षोपपत्तिः कथञ्चित् मोक्षोपपत्तिः अस्माभिः वक्तुं शक्यते यतोहि अचेतनप्रधानस्य परिणामाः एते सर्वे तदपेक्षया अत्यन्तविलक्षणः पुरुषः स तु तप्यः अचेतनप्रधानस्य परिणामास्तु तस्य तापकाः भवन्ति तत्संयोगः तापहेतुः इति यः पुरुषः अवगच्छति सः अचेतनप्रधानपरिणामसंयोगे वैराग्यं प्राप्नोति वैराग्ये प्राप्ते अचेतनप्रधानमेव स्वयं स्वकीयम् स्वकीय उपयोगाभावम् एतं प्रति उपयोगाभावम् आलोच्य इति तु काव्यकल्पना इव चेत् अन्यो विषयः शास्त्रं चेत् कथमिति न ज्ञायते अचेतनप्रधानं निवर्तते स्वभावादेव निवर्तते इति आलोच्य इत्यस्य अर्थो नास्ति स्वभावादेव निवर्तते इति अवगतं खलु एवं कथञ्चित् मोक्षोपपत्तिः यस्य पुरुषस्य वैराग्यं प्राप्तं तस्य अन्तःकरणनिरोधादिद्वारा मोक्षः उपपद्यते इति मया वक्तुं शक्यते इति सः मन्यते अत्रोच्यते वेगेन पठित्वा समापयामि किञ्चिदेव अस्ति अत्र विषयस्तु अस्माकं प्रसिद्धः एव इदानीं किम् उच्यते भवतां प्रश्नस्तु परमार्थदशां स्वीकृत्य इति भाति एवं खलु एकात्मवादे इदं सर्वं नोपपद्यते एक एव आत्मा अद्वितीयः इत्यस्मिन् वादे इदं सर्वं नोपपद्यते इति भवतां प्रश्नो वा तर्हि प्रश्न एव न कर्तव्यः इति यतः न एकत्वादेव तप्यतापकभावानुपपत्तेः एकः यः आत्मा अस्ति तद्दृष्ट्या तप्यतापकभाव एव नास्ति तप्यः संसारोऽपि नास्ति स्वस्य तापकत्वमपि नास्ति एकस्य तस्य अद्वितीयस्य आत्मनः तप्यसम्बन्धोऽपि नास्ति तप्यत्वमपि नास्ति तापकसम्बन्धोऽपि नास्ति इत्येव मम मतं मया तु आत्मनः तापकभावः नाङ्गीकृतः नैव अङ्गीकृतः एकस्य आत्मनः इति एकत्वादेव तप्यतापकभावानुपपत्तेः भवेदेशदोषो यद्यनेकात्मतायां भवेदेशदोषो यद्येकात्मतायां तापकौ अन्योन्यस्य
विषयविषयीभावं प्रतिपद्येयाताम् पश्यन्तु एकात्मकताम् आदाय भवान् पृच्छति तर्हि कोऽर्थः आत्मा एक एव अद्वितीयः इति तर्हि कः तापकः कः तप्यः किमपि नास्ति इति एकात्मतायां तप्यतापकौ अन्योन्यस्य विषयविषयीभावं प्रतिपद्येयात् अन्यः अन्यस्य इति अन्यः अन्यस्य विषयविषयीभावं प्रतिपद्येयाताम् एकात्मतायां तप्यतापकौ अन्योन्यस्य विषये प्रतिपद्येयाताम् इत्युक्ते एकात्मतायां स्वीकृतायामपि एकात्मत्ववादे स्थित्वा एकात्मतादृष्ट्या एव मया तप्यतापकभावः उक्तः स्यात् चेत् भवता अयं दोषः आक्षेप्तुं शक्येत इति अत्र पङ्क्त्यर्थयोजने क्लेशो भवति पश्यतु भवेदेष दोषः यद् एकात्मतायां तप्यतापकौ अन्योन्यस्य विषयविषयीभावं प्रतिपद्येयातां न त्वेतत् अस्ति एकत्वादेव इति कथं वक्तव्यं मया अद्वैतिना एकात्मभावे स्थित्वा सर्वं संसारव्यवहारं तथैव उपपादयितुं यत्नः कृतः स्यात् चेत् भवता एवं प्रष्टुं शक्यते तथा नास्ति एकात्मदृष्टिः इति काचन दृष्टिरस्ति मम सा पारमार्थिकी दृष्टिः तस्यां दृष्टौ स्थित्वा इदं सर्वं मया नोपपाद्यते इति अवगन्तव्यम् इति यथा ह्यग्निः एकः सन् किम् आम् एवम् एकात्मतायां स्थित्वा इति वा एकात्मतायां स्थित्वा इदं सर्वम् उच्येत तर्हि भवता प्रष्टुं शक्यते तथा नास्ति न ह्यग्निरेकः सन् स्वात्मानं दहति प्रकाशयति वा अस्तु स्वमात्मानमिति वा स्वात्मानमिति वा दहति अग्निः एकः खलु इत्युक्ते अग्निः दाह्यम् अन्यं दहति अग्निरेकः सन् दहति इति नास्ति तर्हि मम एकात्मवादे स्थित्वा भवान् भिन्नात्मवाददशायां निरूपणीयं चोद्यम् आदाय आगच्छति अयं मम क्लेशः एवं न कर्तव्यमिति न हि अग्निरेकः सन् स्वमात्मानं दहति प्रकाशयति वा सत्यप्यौष्ण्यप्रकाशादि धर्मभेदे परिणामित्वे च यद्यपि तस्य परिणामित्वमस्ति धर्मभेदोऽप्यस्ति तथापि स्वं दहति प्रकाशयति इति नास्ति अत्र तु अद्वितीयस्य आत्मनः धर्मकृतभेदोऽपि नास्ति अग्नेर्विषये औष्ण्यमिति धर्मः अस्य परिणामो वर्तते सर्वं वर्तते तथापि स्वमेव दहति स्वमेव प्रकाशयति इति नास्ति तर्हि किमु वक्तव्यं धर्मकृतभेदोऽपि नास्ति यस्य आत्मतत्त्वस्य सः कं तापयति केन तप्यते किमपि नास्ति किमु उच्यते किमु वक्तव्यं कूटस्थे ब्रह्मणि एकस्मिन् तप्यतापकभावः सम्भवेत् कः पुनरयं तप्यतापकभावः स्यात् इति क्व पुनरयं तप्यतापकभावः स्यात् इति तर्हि तप्यतापकभावः कुत्र भवति भोः इदानीं भवता परमार्थदृष्टिः व्याख्याता तर्हि कुत्र भवति अयं तप्यतापकभावः तदुच्यताम् उच्यते किं न पश्यसि कर्मभूतः जीवद्देहः तप्यः तापकः सविता इति तापकः इति लोकरीत्या औष्ण्यं दत्वा तापयति इति उच्यते किमर्थं मां पृच्छसि भवान् पृच्छसि त्वं न स्वयं न पश्यसि वा इति आदित्यः ज्वलन् जीवस्य देहं तापयति जीवस्तु तापम् अनुभवति जीवस्तु तापं नाम जीवशरीरं तप्यते आदित्यस्तु तापकः दृश्यते खलु इति एकम् उक्तं किं न पश्यसि कर्मभूतो जीवद्देहः कर्मभूतः तापयति क्रियायाः कर्म तापयति कः तापयति आदित्यः कर्मभूतः जीवद्देहः तप्यः तापकः सविता इति ननु तप्तिर्नाम दुःखम् इदं किमर्थम् उक्तम् इत्युक्ते अग्रे एका कोटिः नेतव्या भोः तप्तिर्नाम किं भवता किं चिन्त्यते शरीरे विद्यमानम् औष्ण्यमिति वा तथा न तप्तिर्नाम दुःखं सा चेतयितुः न अचेतनस्य देहस्य दुःखं खलु मया विवक्षितं तत् औष्ण्यमिति अर्थो न तत् चेतनस्यैव भवति न देहस्य यदि हि देहस्यैव तप्तिः स्यात् सा देहनाशे स्वयमेव नश्यति इति तन्नाशाय साधनं नैषितव्यं स्यात् देहस्यैव तापश्चेत् तत् स्वयमेव नश्यति इति कृत्वा मम यत्नस्तु किमर्थं नैव स्यात् उच्यते
देहाभावेपि केवलस्य चेतनस्य तप्तिर्न दृष्टा तर्हि देहस्य न चेतनस्य इति भवता उक्तं किं केवलस्य चेतनस्य दुःखमस्ति वा एतद् विवेचयितुम् एवमेव तं पूर्वपक्षिणं पीडयन् उत्तरम् आनयति तदर्थं प्राचीनशैली तर्हि देहस्य न चेतनस्य इति उक्तं किं केवलस्य चेतनस्य तप्तिः दुःखम् अस्ति वा नास्ति किल देहाभावेपि केवलस्य चेतनस्य तप्तिर्न दृष्टा देहसम्बन्धे सत्येव दृष्टा तर्हि पर्यालोच्यतां देहसम्बन्धे सति कथं दुःखम् आगतमिति न च त्वयापि तप्तिर्नाम विक्रिया चेतयितुः केवलस्य इष्यते त्वया साङ्ख्येन केवलस्य चेतनस्य दुःखमिष्यते वा नेष्यते नापि देहचेतनयोः संहतत्वं देहश्च चेतनश्च संहतः इति नेष्यते चेतनस्तु न संघाते प्रविशति स तु असंहतः सर्वथा इत्येव वक्तव्यं नापि देहचेतनयोः संहतत्वम् अशुद्ध्यादिदोषप्रसङ्गात् न च तप्तेरेव तप्तिम् अभ्युपगच्छसि तर्हि कस्य तप्तिः इति वक्तव्यं त्वयापि वक्तव्यं परीक्षतां देहस्य तप्तिर्वा अन्तःकरणस्य तप्तिर्वा आत्मनस्तप्तिर्वा विवेचनं क्रियताम् इति न त्रयाणामपि नास्ति इति जातम् इदानीं केवलस्य देहस्य नास्ति केवलस्य देहस्य तप्तिरस्ति इत्युक्ते औष्ण्यसम्बन्धो भवति तावदेव तदर्थं मुमुक्षोः तद्वारणाय मुमुक्षोः प्रवृत्तिर्वा नास्ति तत् स्वयमेव गच्छति एतदर्थं न प्रवृत्तिः दुःखम् अनुभूय तन्निवृत्त्यर्थं प्रवृत्तिः कस्य इदं दुःखं विवेचनं क्रियताम् इति जडस्य देहस्य इति न वक्तुं शक्यते केवलस्य आत्मनः इति वक्तुं न शक्यते तर्हि कस्य दुःखस्यैव दुःखमिति उच्यते वा तदेव अग्रे कस्य इदं दुःखं न च तप्तेरेव तप्तिम् अभ्युपगच्छसि तप्तेरेव तप्तिः दुःखस्यैव दुःखम् इति उक्तं स्यात् एवं वक्तुं शक्यते वा न च तप्तेरेव तप्तिम् अभ्युगच्छसि कथं तवापि तप्यतापकभावः उच्यतां तव मते साङ्ख्यमते तप्यतापकभावः कथं कः तप्यः कः तापकः एवं तप्तेरेव तप्तिः इति त्वयापि न वक्तुं शक्यते तर्हि सः साङ्ख्यो वदति सत्वं तप्यं तापकं रजः मया सम्यक् उच्यते शृणु इति साङ्ख्यः आगच्छति सत्वं तप्यं सत्वं नाम अन्तःकरणं तापकः कः रजोगुणः अन्तःकरणे एव विद्यमानः रजोगुणः अन्तःकरणं तापयति सम्यक् जातम् इदानीं देहस्य तप्यत्वम् इति नोच्यते आत्मनः केवलस्य आत्मनः तप्यत्वम् इत्यपि नोच्यते तप्यत्वम् अन्तःकरणस्य तापकत्वं रजोगुणस्य इति चेत् न एवं अस्तु तदस्तु तदेव इदानीम् अन्तःकरणं तप्यं वर्तते अन्तःकरणस्य अन्तःकरणं दुःखम् अनुभूय इदानीं पुरुषस्य दुःखनिवृत्त्यर्थं शास्त्रं वा अन्तःकरणस्य दुःखनिवृत्त्यर्थं वा इति प्रष्टव्यं शास्त्रं कं प्रति पुरुषस्य उपदेशं करोति वा अन्तःकरणस्य उपदेशं करोति वा इति केवलस्य अन्तःकरणस्य तदपि न केवलस्य अन्तःकरणस्य तप्यत्वं कुत्रचित् वक्तुं शक्यते वा चेतनसम्बन्धं विना न शक्यते अग्रे किमस्ति पश्यामः न ताभ्यां चेतनस्य संहतत्वानुपपत्तेः इदानीं सत्वम् अन्तःकरणे एव दुःखमस्ति इति अन्तःकरणे एव दुःखमस्ति इति वयमपि वदामः अस्माकं शास्त्रेपि एवमस्ति अन्तःकरणस्य एव परिणामः दुःखं न आत्मनः आत्मनि तु तद् आरोप्य अवगन्तव्यम् अपेक्षते आरोपितं दुःखम् आत्मन्यस्ति तदपेक्षते तत् त्वयापि वक्तव्यम् अन्तःकरणस्य तत्र परिणामः कश्चन जायते प्रतिकूलपरिणामः इति स तु परिणामः अन्तःकरणस्य धर्मो भवतु तेन दुःखाकारेण परिणममानवृत्तिविशिष्टेन अन्तःकरणेन अस्य जीवात्मनः तादात्म्याध्यासो वक्तव्यः तद् यावत्पर्यन्तं नोच्यते तावत्पर्यन्तं मम दुःखम् इत्यस्य अर्थो न भवति इति तत्त्वया उच्यते वा इति द्रष्टव्यं ताभ्यां चेतनस्य संहतत्वानुपपत्तेः वस्तुतः संहतत्वं वक्तुं न शक्यते अन्तःकरणं दुःखवत् उच्यताम् अन्तःकरणं तप्यस्य अन्तःकरणस्य चेतनेन आत्मना सह कः सम्बन्धः इति वक्तव्यं वस्तुतस्तादात्म्यम् इति वक्तुं शक्यते वा
न शक्यते चेतनाचेतनयोः तादात्म्यानुपपत्तेः तर्हि किं वक्तव्यम् आध्यासिकं तादात्म्यमिति वक्तव्यम् अन्यथा वस्तुतः संहतत्वम् उक्तं स्यात् तदेव उच्यते ताभ्यां चेतनस्य संहतत्वानुपपत्तेः वस्तुतः संहतत्वानुपपत्तेः सत्त्वानुरोधित्वात् चेतनोऽपि तप्यते इति वक्तव्यं तर्हि भोः संहतः जातः इति न अन्तःकरणं तप्यं किमस्ति अन्तःकरणं तप्येन अन्तःकरणेन सह अयं चेतनः वस्तुतः एकीभूतः इति न वक्तव्यं तर्हि कथं चेतनस्य दुःखं कथं वर्ण्यताम् इत्युक्ते तप्यानुरोधित्वात् सत्त्वानुरोधित्वात् अन्तःकरणानुरोधित्वात् तापविशिष्ट अन्तःकरणानुरोधित्वात् इति वक्तव्यं तापविशिष्ट अन्तःकरणानुरोधी वर्तते अयं पुरुषः चेतनः वक्तव्यं त्वया एव वक्तव्यमिति सत्त्वानुरोधित्वात् चेतनोऽपि तप्यते तर्हि वक्तव्यं किमिदं चेतनस्य सत्त्वानुरोधित्वम् इत्युक्ते लोके किं वक्तव्यम् अहं भवदनुरोधी अस्मि चेत् अनुसारित्वमात्रं न भवदीयदुःखेन मम दुःखम् अपेक्षते चेत् भवता सह कश्चित् अध्यासः अपेक्षते अयं मम इति तस्य दुःखं चेत् ममापि दुःखं पुत्रे नष्टे पुष्टे एवम् उच्यते खलु ममैव इति तत् स्वसम्बन्धित्वेन अध्यासो वर्तते अन्यथा कथं तत्र तत्र दुःखवृत्तिरस्ति इति कृत्वा ममापि दुःखं कथम् आगतम् एवञ्च अनिरोधित्वं नाम यथा कथञ्चित् अनिरोधित्वं न तत्र अध्यासपूर्वकम् अनिरोधित्वम् अपेक्षते सत्त्वानुरोधित्वात् चेतनोऽपि तप्यते इत्यापतति इव शब्दयोग न सत्त्वानुरोधात् चेतनोऽपि तप्यत इव इत्यापतति वस्तुतस्तप्यते इति उच्यते चेत् असङ्गत्वभङ्गः तर्हि तप्यते इव इति वक्तव्यं तर्हि क्रमेण अद्वैतं प्रविशन् अस्ति साङ्ख्यः तप्यते इव इत्यापतति इव शब्दप्रयोगात् न चेत् तप्यते न इव शब्दो दोषाय इत्यस्ति वा पङ्क्तिः अत्र नास्ति किम् अस्ति किं पठतु परमार्थस्तर्हि न तप्यते इत्यायाति यदि परमार्थतो न तप्यते तर्हि इव इति किमर्थं वक्तव्यं न वस्तुतस्तप्यते चेत् तप्यते इव इति किमर्थं वक्तव्यं वस्तुतस्तप्यते चेत् किमर्थं तप्यते इव इति वक्तव्यं न हि डुण्डुभः सर्पः इत्येतावता सविषो भवति न चेत् तप्यते न इव शब्दो दोषाय वस्तुतः यदि न तप्यते तर्हि इव इति वक्तुं शक्यते तप्यते इव वस्तुतस्तु न तप्यते इति अभिप्रायेण इव इति वक्तव्यं न हि डुण्डुभः सर्पः इव डुण्डुभः इति कः अन्यः कश्चन सः सर्पो न वस्तुतः सर्पो न सर्पवत् दृश्यते डुण्डुभः सर्पः इव इत्येतावता सविषो भवति सविषस्तु न भवति डुण्डुभः कः इति मया ज्ञायते तस्य वक्तुं शब्दान्तरं न ज्ञायते प्राणिविशेष एव तत्र वाप्यां सर्पः दृश्यते खलु जलसर्पः सः तस्य विषं नास्ति सः सर्प इव दृश्यते परन्तु सर्पो न विषं नास्ति किमपि नास्ति अत्यन्तस्वल्पम् अतिस्वल्पं मरणं न भवति एकस्मिन् दिने लङ्घनं कर्तव्यं तावदेव इति डुण्डुभेन दष्टे सति भोजनं त्यक्तव्यम् एकस्मिन् दिने तावता शाम्यति इति वर्तते न हि डुण्डुभः सर्पः इव इत्येतावता सविषो भवति सर्पो वा डुण्डुभः इत्येतावता निर्विषो भवति न भवति इव इति उच्यते खलु परमार्थतो न इत्येव अतश्च तर्हि किं कर्तव्यम् इत्युक्ते अन्तःकरणस्य सम्बन्धः कीदृशः वक्तव्यः अन्तःकरणगतस्य दुःखस्य आत्मन्य अनुभवः कुतः इत्युक्ते मया त्वया च किं वक्तव्यम् अध्यासवशात् इत्येव वक्तव्यं स च भेदेन अध्यासो वा अभेदेन अध्यासो वा इत्युक्ते अभेदेनैव अध्यासः इति वक्तव्यं यथा अहम् इत्यस्य अस्यां प्रतीतौ सः निलीनो वर्तते अन्तःकरणस्वभावः एवं खलु पुत्रभार्यादयः यथा पृथक् दृश्यन्ते
तथा नैव दृश्यते इति कृत्वा अहमित्यस्मिन् अनुभवे प्रविष्टत्वात् तादात्म्याध्यासः इत्येव वक्तव्यं। यद्येवम् अध्यासः तर्हि कुतः अध्यासः? अध्यासो नाम भ्रमः। भ्रमस्य कारणमन्वेष्टव्यं। भ्रमस्य कारणम् अज्ञानं। तर्हि अज्ञानकृतमिदं अज्ञानकृतः अयं तप्यतापकभावः इति त्वयापि अङ्गीकृतं। ततश्च अविद्याकृतोऽयं तप्यतापकभावो न पारमार्थिकः इत्यभ्युपगन्तव्यम् इति न एवं सति ममापि किञ्चित् दुष्यति, ममापि किमपि दुष्यति। सर्वोऽप्ययं तप्यतापकभावापन्नः संसारव्यवहारः अविद्याकृतः इत्यायाति। ममापि कोऽपि दोषो नास्ति इदानीं, यतोहि ममापि न किञ्चित् दुष्यति। अथ पारमार्थिकमेव चेतनस्य तप्यतापकभावम् अभ्युपगच्छसि तवैव सुतराम् अनिर्मोक्षप्रसज्येत। तप्यतापकभावो वास्तविकः इति येन केनापि वक्तुम् आरब्धं चेत् अनिर्मोक्षप्रसङ्ग एव। तवैव सुतराम् अनिर्मोक्षप्रसज्येत। नित्यत्वाभ्युपगमाच्च तापकस्य, तापकस्तु नित्यः, तप्योपि नित्यः, तर्हि तप्यतापकभावसम्बन्धोपि नित्यो वक्तव्यः इत्येवं तप्यतापकशक्त्योर्नित्यत्वेपि सनिमित्तसंयोगापेक्षत्वात् तप्ते निमित्तादर्शननिवृत्तौ आत्यन्तिकसंयोगोपरमः ततश्च आत्यन्तिको मोक्षः उपपन्नः इति चेत् सः पृच्छति, भोः इदं यद्यपि तप्यं नित्यं तापकं नित्यं, तापकः तापकः अचेतनप्रधानं, तापकम् अचेतनप्रधानं, तप्यः पुरुषः, द्वयोरपि नित्यत्वमस्ति। तथापि तयोः संयोगस्तु सनिमित्तः निर्निमित्तो न इत्युक्ते पुनः समाहित एव प्रश्नः तथापि क्रियते इति भाति। तप्यतापकशक्त्योर्नित्यत्वेपि इत्युक्ते तप्यस्य तप्यत्वयोग्यत्वमस्ति पुरुषस्य, तापकस्यापि तापकत्वयोग्यत्वमस्ति। तद् योग्यत्वं शक्तिशब्देन उच्यते। तत्र शक्त्योर्नित्यत्वं वर्तते इति कृत्वा सर्वदा तप्यतापकभावो भवति इति नास्ति। शक्तिरस्ति, परन्तु निमित्ते सति खलु कार्यं भवति इति रीत्या सनिमित्तकसंयोगापेक्षत्वात् तप्तेः निमित्तं वर्तते। तथा च तप्तेः संयोगनिमित्त अदर्शनात् निवृत्तौ आत्यन्तिकसंयोगोपरमः तप्तेः क्षणं अन्यथा पठितं वा? सनिमित्तकसंयोगापेक्षत्वात् तप्तेः तत्र कम संयोगनिमित्त अदर्शनात् निवृत्तौ निवर्तते। अयं संयोगो निवर्तते कदा? संयोगनिमित्तं यदा न भवति, संयोगनिमित्तं भोगवासना एव संयोगनिमित्तं पुरुषस्य, भोगवासना एव संयोगनिमित्तं भोः। सा वासना निवर्तते चेत् संयोगनिमित्त अदर्शने संयोगस्वयमेव निवर्तते अचेतनप्रधानस्य इत्युक्त्वा आत्यन्तिकसंयोगोपरमस्सिद्ध्यति। तथा च पुरुषस्य मोक्षो भवति इति निरूपयितुं शक्यते किल। ततश्च आत्यन्तिको मोक्षः उपपन्न इति चेत् न अदर्शनस्य तमसः नित्यत्वाभ्युपगमात्। तमसः इत्युक्ते तमो गुणस्य इत्यर्थः। अदर्शनस्य, अदर्शनं नाम किं? संयोगनिमित्तादर्शनम् इत्युक्तं खलु। संयोगस्य निमित्तं न दृश्यते इत्युक्तं। संयोगस्य निमित्तं न दृश्यते इत्युक्ते तमो गुणः इत्यर्थः। कथम् इति वदामि। संयोगनिमित्तं न दृश्यते इत्यस्य कथमुक्तं? संयोगस्य निमित्तं भोगवासना, पुरुषस्य भोगवासना न दृश्यते इत्युक्तं। न दृश्यते इत्यस्य अर्थः कः इति प्रष्टव्यं। भोगवासना नष्टा, तेन उत्तरं वक्तव्यं। नष्टा इत्यस्य अर्थः कः? विलयं गतः। कुत्र विलयं गतः? अचेतनप्रधाने। तर्हि अचेतनप्रधाने तमो गुणः यः वर्तते तत्र तत्स्वरूपेण तिष्ठति इत्यर्थः। अस्ति एव शक्तिः स्यात्, तावदेव इति तत्र तस्य बन्धनं कर्तव्यं। सत्कार्यवादी अस्ति इति कृत्वा एवं रूपेण असत्कार्यवादिनां सकाशे अयं तर्कः न कर्तुं शक्यते, नैयायिकानां सकाशे न कर्तुं शक्यते। तेषाम् अत्यन्त उच्छेदस्वीकारात् तत्सकाशे अन्यप्रश्नः कर्तव्यः। सर्वं विवेकः अपेक्षते। कुत्र कथं तस्य प्रतिबन्धी कथं दातव्यः तदर्थमेव। अदर्शनस्य तमसः नित्यत्वाभ्युपगमात् इति संक्षेपेण लिखितम्।
अदर्शनं नाम एवं रीत्या पर्यालोच्यमाने तमोगुणविशिष्टम् अचेतनप्रधानम् इति पर्यवस्यति। तव भोगवासना न दृश्यते इत्युक्ते तमोगुणोपाधिक अचेतनप्रधानात्मना तिष्ठति इत्यर्थः। गता इति न, तमोगुणात्मक अचेतनप्रधानात्मना तिष्ठति इत्येवर्थः। कुत्रापि न गता, सा तत्रैव अस्ति। अचेतनप्रधानस्यापि मूलोच्छेदः यदि त्वया कर्तुं शक्यते तर्हि त्वम् अद्वैती जातः। मायैव सा शब्दान्तरेण उच्यते इति भविष्यति। तत्त्वज्ञानेन अचेतनप्रधानस्यापि मूलोच्छेदो भवति इत्युच्यते चेत् माया इत्येव अर्थः तस्य, शब्दान्तरं तावदेव। अदर्शनस्य तमसः नित्यत्वाभ्युपगमात् गुणानां च उद्भव अभिभवयोः अनियतत्वात् अनियतसंयोगनिमित्तो परमः इति वियोगस्यापि अनियतत्वात् सांख्यस्यैव अनिर्मोक्षः अपरिहार्यः स्यात्। संयोगनिमित्तमपि नित्यमिति गुणानां च उद्भव अभिभवयोः अनियतत्वात् अनियतसंयोगनिमित्तो परमः। संयोगनिमित्तस्य उपरमोपि अनियत एव। एतेषां गुणानां परस्पर उद्भव अभिभवशीलत्वं वर्तते, कारिकायां वर्णितं। तस्मात् एकया वस्तुगत्या तु तव संयोगनिमित्त उपरमोपि न शक्यः इत्येव तन्मते इति कृत्वा अनिर्मोक्षप्रसङ्ग एव। नियतत्वं नास्ति इति, अनियतक्रमेणैव उद्भव अभिभवस्वभावाः गुणाः। भोगवासना निमित्तमिति उच्यते कुत्रचित्, तथा न, इति स्वभाव एव अयम् इत्यपि उच्यते। सर्वं तैरेव उच्यते। तत्र तथा अस्ति तावता इदम् उक्तं। तेषाम् गुणानां च उद्भव अभिभवयोः अनियतत्वात् अनियतसंयोगनिमित्तो परमः इति संयोगस्यापि अनियतत्वात् सांख्यस्यैव अनिर्मोक्षः अपरिहार्यः स्यात्। औपनिषदस्य तु आत्मैकत्वाभ्युपगमात् औपनिषदे दर्शने किं भवति? आत्मैकत्वाभ्युपगमात् एकस्य च विषयविषयीभावानुपपत्तेः। एक एव खलु मया आत्मा अङ्गीकृतः, तस्य तप्यतापकभावः कथमित्येव न प्रष्टव्यम्। एक एव आत्मा परमार्थतः। तस्य विषयविषयीभावानुपपत्तेः परमार्थदृष्ट्या विषयविषयीभावः अस्ति वा? नास्ति। तव तु किं भवति? नानात्मानः परमार्थतः वर्तन्ते, अचेतनप्रधानमपि परमार्थतः अस्ति, तस्य परिणामाः अपि परमार्थतः सन्ति इत्यस्यां स्थितौ त्वं वर्तसे। तर्हि तप्यतापकभावोपि परमार्थतो वक्तव्यः इति बलादायाति इति न विस्मर्तव्यम्। अस्माकं तथा नास्ति। परमार्थदृष्ट्या एकस्यैव आत्मनः परमार्थत्वात् तस्य तप्यतापकभावात्मकत्वमेव नास्ति इति कृत्वा विषयविषयीभावानुपपत्तेः विकारभेदस्य च वाचारम्भणमात्रत्वश्रवणात् अनिर्मोक्षशङ्का स्वप्नेपि नोपजायते। तत्त्वज्ञानमात्रम् अपेक्षते, अविद्यायां निवृत्तायां न किञ्चित् कर्तव्यमस्ति इति। तर्हि तप्यता कस्मात् मोक्षः इत्युक्ते संसारादेव। संसारान् मोक्षः इति कुतः उच्यते? दशाम् अविद्याकृताम् अङ्गीकृत्य। नास्ति चेत् नास्ति एव, अस्ति चेत् निवर्त्यतां तावदेव। स्वयमेव आलोचनीयं, मम संसारः अस्ति वा इति। अस्ति चेत् निवर्त्यतां तावदेव। तव शिरसि केनापि संसारः न आपादितः, त्वया अनुभूयते तावदेव। व्यवहारे तु यत्र यथा दृष्टः तप्यतापकभावस्तत्र तथैव सः इति न चोदितव्यः, न प्रष्टव्यम् अस्माकं सकाशे। यत्र दृष्टं वा अनुभूयतां, न मम मास्तु तर्हि तत्त्वज्ञानमार्गः आश्रीयताम्, एतावदेव। यत्र यथा दृष्टं तथा स्वीक्रियते इत्येव। अनिर्वचनीयतावादे तस्य अन्तः प्रविश्य क्लेशं जनयितुं वयं न उत्साहामहे इति न परिहर्तव्यो वा भवति अनिर्वचनीयत्वात्। काचित् व्यवस्था अपेक्षते चेत् व्यवस्थां कुर्मः तावदेव। तत्र त्वया यथा परिहर्तव्यम् इति तथा तव दुर्गतिः तथा मम नास्ति इत्येव। अस्तु।